यजमानाय मदियम्यमहेश्वरा कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौतागिरः पुंसां विमलैः शब्दवारिणः तमश्चाचार्यजं भिन्नं तस्मै पाणिनये नमः आयिगुण ऋक ए ओं ऐ औच हयवरक लण यमगणनम जभय गढ दश जगगढ दश कफ चट थ चट तव कफय शस सर हल इति माहेश्वराणि सूत्राणि मृद्यादैश अदे गुण इयो गुण वृद्धि नहातु लोकार्ध धातुके गिरिचा दीदी वेबीता हलो अनंतरा संयोगा मुखनासिका वचनोन्नासिका तुल्यास्य प्रयत्नं सरणं ीर्विकर्ण्योनिकासामर्ण्यं वाच्यं नाद्रौ ईदुदेद्विवचनं प्रगृह्यं अदसो मा शे निपात एका जनान् ओं सम्बुद्धौ साकल्यस्येतावनार्षे उयां ऊं ईदुदौ च सप्तम्यर्थे आद्यन्तवदेकस्मिन् तरप्तमपौगणपवचनस्य संख्या शान्ता षट् दणि च तप्तपतो निष्ठा सर्वादीनि सर्वनामानि विभाषादिक् समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे वन्दे च विभाषासि प्रथमचरद्वयाप्रपादद्विपयमेवाश्च पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायां स्वमज्ञातिधनाख्यायाम् अनन्तरं महर्योः संव्यायोः स्वरादिनिपातमव्ययं तद्धितश्चा सर्वविभक्तिः कृणमे छन्दा त्वातोऽसुनुकसुना अव्ययीभावश्च श्रीसर्वनामस्थानम् सुरनपुंसकस्य न वेति विभाषा इत्यथा सम्प्रसारणम् आद्यन्तौ टकितौ विरचोद्यात्परा ये च ग्रस्वादेशे सचिवस्थाने योगा अनेकादशित् सर्वस्य स्थानिपदादेशो नन्विधौ अचापरस्मिन् पूर्वविधौ नापदान्तवर्णानुस्वारदीर्घजश्चरविधिषु विवचेची अदर्शनं लोपः प्रत्ययस्य लुक्ष्लुपः प्रत्ययलोपे प्रत्ययलक्षण ललन्तानस्य अचोद्यादि अलोन्द्यात् पूर्वभः तस्मिन् निर्दिष्टे पूर्वस्य दशमादित्यस्य स्वरं रूपं सप्तस्य सप्तसंज्ञा अणिस्वर्णस्य च प्रत्ययः तपरसत्कारस्य आर्यन्त्येन सहेता येन विस्तदन्तस्य संज्ञा वक्तव्या यदानीनि च येन राचां देशे इति प्रथमः पादः